अस्याम ईपीजी पाठशालायां भवतां स्वागतं। मम नाम डॉक्टर देवेंद्र प्रसाद मिश्रा। अहम श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायक आचार्योस्मि। एतस्मिन् पाठे भवान ऋग्वेदस्य अग्निमरुत सूक्तोक्त मंत्राणां तत्रोपवर्णितानां विषयाणां च अध्ययनं करिष्यति। ऋग्यजुः सामाथर्वाख्यस् चत्वारो वेदाः वर्तन्ते। ऋग्वेदो होतुः पुरोधसस् तदनुयायिनां च धर्ममाचष्टे। यजुर्वेदो अध्वर्योः पुरोधसस् तदनुयायिनां च धर्ममाचष्टे। सामवेदः उद्गातुः पुरोधसस् तदनुयायिनां च धर्ममाचष्टे। तथा च यज्ञीय ब्राह्मणो सर्वैः विधिः अथर्वोक्त दिशा विधेय इति। ऋग्वेदेन होता करोति, सामवेदेन उद्गाता, यजुर्वेदेनाध्वर्युः सर्वैर्ब्रह्मा इति सायणाचार्यणापि उक्तम्। अतः भारतीय परंपरानुसारं ऋग्वेदो यज्ञ विषयक होत्रीणां ऋतुजां च तत्सहायकानां वेदो वर्तते। ऋग्वेदस्य बहूनि सूक्तानि विकसित यज्ञ विधानस्य पूर्वरूपेण नियमनत्वात् पूर्वकालिकानि वर्तन्ते। ऋग्वेदस्य ऐतरेय ब्राह्मणः कौशिकी ब्राह्मणश्चेति ब्राह्मणद्वयं, तदयं ब्राह्मण भागोपि वेद एव वर्तते। ब्राह्मणग्रन्थाः यज्ञानुष्ठानस्य विस्तृतं वर्णनं कुर्वन्ति। आख्यानकथानाम् अपि ब्राह्मणग्रन्थेषु वर्णनं प्राप्यते। ऋग्वेदीय दशमण्डलेषु अनेकेषु सूक्तेषु लौकिकं व्यावहारिकविषयाणां च गभीरं वर्णनमस्ति। अतः ब्राह्मणं नाम कर्मणस्तन्मन्त्राणां च व्याख्यानग्रन्थः। अस्मिन् अग्निमरुत्सूक्तस्य परिचयः, अग्निमरुत्सूक्तस्य महत्त्वं, दार्शनिकविचारधाराश्च, अग्निमरुत्सूक्तोक्तमन्त्राणां प्रतिपाद्यविषयाः, ततः परं प्रतीत्यं चारुमध्वरम् इति प्रथममन्त्रस्य पाठः, नहि देवो नमर्त्यो इति द्वितीयमन्त्रस्य पाठः, ये महो रजसो विदुर्विश्वे इति तृतीयमन्त्रस्य पाठः, ततः य उग्रा अर्कमान् ऋचुः इति चतुर्थमन्त्रस्य पाठः, ये शुभ्राः घोरवर्पसः इति पञ्चममन्त्रस्य पाठः, ततः ये नाकस्याधिरोचने इति षष्ठमन्त्रस्य पाठः, ततः परं य इङ्खयन्ति पर्वतान् इति सप्तममन्त्रस्य पाठः, आये तन्वन्ति रश्मिभिः इति अष्टममन्त्रस्य पाठः, ततः अभित्वा पूर्वपीतये इति नवममन्त्रस्य पाठः वर्तते। अग्निमरुत्सूक्तस्य परिचयः। ऋग्वेदस्य सकलशाखायाः प्रथममण्डलस्य एकोनविंशतितमे सूक्ते अग्निमरुत्सूक्तं पठितं वर्तते। ऋक् अर्चनी, अर्चते अनया सा अर्चनी, अर्चनीत्यमुपमर्थं ऋक् शब्द आचष्टे। अर्चते प्रशस्यते अनया देवविशेषः, क्रियाविशेषस् तत्साधनविशेषो वेत्रिक् शब्द व्युत्पत्तिरिति। ऋग्वेदसंहिता छन्दोबद्धा अस्ति, किञ्च ब्राह्मणग्रन्थाः सर्वथा गद्यात्मका एव सन्ति। ऋग्मन्त्रेषु देवस्तुतीनां प्राधान्यं वर्तते। ब्राह्मणानां विषयो वर्तते विधिः। विधिः शब्दस्यार्थो भवति यज्ञस्, तथा तस्यांगानां मुपांगानां चानुष्ठानस्योपदेशः। ऋग्वेदे तावत् आध्यात्मिका
आधिभौतिका आधिदैविकाश्च विषया यत्र तत्र प्रकीर्णाः समुपलभ्यन्ते। सम्प्रति ऋग्वेदस्य प्रचलिता संहिता साकलशाखीया एव वर्तते। अस्या ऋचो मेधातिथि ऋषिः अग्निमरुतौ देवते गायत्री च छन्दः। अग्निः मरुतश्च ऋग्वेदसंहितायाम् अनेकेषु सूक्तेषु वर्णितः स्तुतश्च। अस्यां ऋचि मेधातिथि ऋषि विशेषेण अग्निं मरुतां च यज्ञे सोमपानाय आह्वानं करोति। प्रतित्युं चाग्नि मरुतमित्यनुक्रमणिकां चित्ते निधाय प्रतित्यमिति सूक्त प्रतीक ग्रहणम्। नवर्च मग्निमारुतमिदं सूक्तमस्ति। अग्ना मरुतो देवता अस्येति विग्रहे सास्य देवतेत्यणि देवता द्वन्द्वे चेत्यनुभय पदवृद्धौ अनंग पवाद इद्रिद्रा वित्यनेनाग्नि पदस्येकारादेशः भवति। इद्रिद्रा वित्यनेनाग्नि पदस्येकारादेशः भवति इत्याशयः। हे अग्ने, अंगवैकल्य रहितेस्मिन् अध्वरे मरुद्भिः देवैः सह सोमपानाय आगच्छतु। अग्निः मरुद्भिः देवैः सह सोमं पिबति इति ऋग्वेदे दृश्यते। अग्निः महामहिमाशाली देवः, तस्य कर्तव्यस्योल्लङ्घयितुं नास्ति कोऽपि देवो मनुष्यो वा समर्थः। अग्नि देवोऽयं कः यः प्रबोध्य ऋषिभिरीड्यते। देवो अयम् अग्निः कविक्रतुः क्रान्तदर्शिनः प्रज्ञा अस्येति बहुशो गीयते। ऋग्वेदे अस्मिन् सर्वं मखरहस्यज्ञानं निहितमस्मिन् सर्वेऽपि रमन्ते देवा इत्येवमर्थको मन्त्रराशिः ये जीयते ऋग्वेदसंहितायां श्लाघ्यः। अग्निः देवानामग्रे तिष्ठन् प्रमुखो यजमानमुपगच्छति। अर्पितानि हवींसि प्राप्य सुरानास्वादयति। तस्मात् देवानां दूतो अयम् अग्निः। भगवती श्रुति कथयति, ॐ अग्निं दूतं पुरोदधे हव्यवाहमुपब्रुवे देवान् आसादयादिह। अग्निना मनुष्याः देवैः सह व्यवहर्तुं शक्नुवन्ति, यागादीन् सम्पादयन्ति। सनेता नर उच्यते, होता च यज्ञस्य ऋत्विक् स यज्ञविधिं निर्वहन् देवान् आह्वयति यजमान कृत द्रव्य त्याग परिग्रहाय। को अयम् मरुद्देवः यः प्रबोध्य ऋषिभिरीड्यते। ते चण्डवाता एव भवन्तु। यद्यपि मरुत्वतः शक्रस्य भ्रातर इमे न शक्रमिव मुख्यदेवता भवन्ति। यद्यपि विशेषतो बाह्यव्यापारा एव लक्ष्यन्ते, अत एव बाह्यार्थ पक्ष प्रोद्बलकाः तन्मन्त्रा इत्यसंशयं स्थूलदृष्ट्या, तथापि तेषां मन्त्रव्यापारवत्त्वं पापमनोरक्षणम् अन्यथा गूढस्वरूपत्वम् इत्यादीनि मन्त्रेभ्यो अवगम्यन्ते। अघेभ्यो रक्षार्थम् अगस्त्यो मरुतः प्रार्थयते अघाद्रक्षत इति। मरुद्देवानां पार्श्वे बहुमहिमा दरीदृश्यन्ते। हे अग्ने, उग्राः मरुतः स्वप्रभावेन वृष्ट्याः जलं सम्पादयन्ति, अतः तैः सह यज्ञेऽस्मिन् आगच्छतु। एते हिंसकानां विनाशक आकृत्यः भयानकाः सन्ति, ओजसा सूर्यस्योपरि भ्राजन्ते, अतः हे अग्ने मरुद्देवैः सह आगच्छतु। मरुद्गणाः स्वसामर्थ्येन समुद्रेषु तरङ्गान् उत्पादयन्ति, आकाशं सूर्यप्रकाशैः सह आच्छादयन्ति, तैः सह आगच्छतु। अस्मिन् यज्ञे मधुरसोमरसं पानाय आगच्छतु। अग्निना सह मरुद्गणाः अपि यज्ञे सोमं पिबन्ति। अग्निमरुत्सूक्तेऽस्मिन् सर्वप्रथममग्निदेवस्यैव क्रियमाणं मन्त्रो दृश्यते। सूक्तस्यास्य
मंत्रांतरेणापि सा ऋषिरग्निदेवस्य सर्वदेवाभिन्नत्वं प्रदर्शयन्नस्य लोकोत्तरं परमेश्वरं वा स्वरूपं दर्शयति। इदञ्चैकस्यैव देवस्य सर्वे देवा विभूतय इति ऋषीणां धारणां प्रकाशयति। अग्निदेवस्य लौकिकं रूपमपि सूक्तकारेण प्रकाशितम्। अग्निदेवस्य त्रीणि शिरांसि सन्ति, त्रिमूर्धानं सप्तरश्मिं गृणीखेन्नूनमग्निं पित्ररूपपस्थेम्। अर्थात् विशेष्य तयोपात्तस्याग्निदेवस्य विशेषणतयोपादीयमानात् त्रिमूर्धानमिति पदादवगतं सम्पद्यते। अतः त्रिमूर्धानमिति पदं यज्ञस्यैव मस्तकत्रयं प्रकाशयति। मखः सवनत्रयरूप मूर्धोपेतो भवति। एवं स्थिते अनेस्त्रीणि शिरांसीत्यस्या मान्यतायाः समर्थनं भगवती श्रुति करोति। नरा संसमिह प्रियमस्मिन् यज्ञे उपह्ववे मधुजिह्वं हविष्कृतं मा। चित्यन्तरिक्षद्युलोकाभिधानानि त्रीणि स्थानानि अग्निदेवस्य सन्ति। ऋषिः कथयति, हे अग्ने, तव देवानामुदर पूरयित्यस्तिस्रो जिह्वाः सन्ति, तथा तव देवैरभिलषितास्तिस्रस्तन्वः त्रीणि पौमानपावकः शुच्यात्मकानि शरीराणि सन्ति। ऋग्वेदो अग्निदेवं घृतपृष्ठं मधुजिह्वं सुजिह्वं शोचिकेशं हरितकेशं च प्रतिपादयति। अस्य हिरण्यवर्णो मुखकेशः, दन्ताश्च दीप्तिमन्ताः सन्ति, सुवर्णसदृशवर्णाश्च सन्ति। अग्निमरुत्सूक्तस्य महत्त्वं दार्शनिकविचारधाराश्च। अस्मिन् सूक्ते सोमपानाय मरुत्संज्ञकदेवविशेषैः सहाग्नेराह्वानं वर्तते। मरुतः बलशालिनः, राक्षसानां विनाशकाः, अतः एतेषामागमनेन यशोभा च वर्धते। अग्निना सह तेषाम् आह्वानं दृश्यते। मरुद्देवाः राक्षसानां दैत्यानां च कृते अतिभयङ्कराः, परन्तु यजमानानां कृतेति सौम्याः। अतएव यज्ञे अग्निना सह तेषाम् आह्वानं वर्तते। ते जलवर्षणप्रकारं विदुः पृथिवीं जलैरार्द्रयन्ति। तेषां महिमा सर्वत्र जनाः पश्यन्ति। अतो यजमानस्तेषामागमनार्थम् अग्निं प्रार्थयति। लोकाः समस्ताः सुखिनः, पृथिवी सस्यशालिनी भविष्यति। द्रोहरहिताः मरुतः पृथिवीं नानाविधैः क्रियाभिः तर्पयिष्यन्ति। मरुतः शुभ्राः, शत्रुसंहारणे कुशलाः, स्वकीयभ्रमणेन उत्पन्नेन झंझावातेन वृक्षान् कंपयन्ति। सर्वत्र जनाः प्रलयमवलोक्यन्ते। मरुतः सूर्यलोकस्योपरि प्रकाशकाः नास्ति। कमपि तिरस्कारः, एतेषां दीप्तिः सर्वत्र प्राप्ताः सन्ति। मरुन्मेघान् संचालयन्ति, पृथिवीं तर्पयन्ति, जनान् उत्साहेन पूरयन्ति। तेषां प्रवहनेन समुद्रमध्ये बहवः तरङ्गाः उत्पद्यन्ते, विनश्यन्ति च। मरुद्देवानां महिमा अपरम्पारा वर्तते। सूर्यकिरणैः सह मरुतः समुद्रमध्ये तरङ्गान् उत्पाद्य समुद्रजलं सोमानं कारयन्ति। अतः हे अग्ने, मरुद्भिः सह तवागमनाय वयं प्रार्थयामि। सर्वे मरुद्गणाः समवयस्काः, समरूपे वर्तमानाः, समतेजस्विनः, युद्धे राक्षसैः सह समयोद्धारः सन्ति। अतः तस्य महिमा गीयते। मरुतः न तु एकदेवविशेष, अपि तु ते देवानां समूहः। एतदर्थं मरुच्छब्दस्य प्रयोगः प्रायो बहुवचनान्त एव दृश्यन्ते। यास्काचार्यैः
निरुक्ते मरुच्छब्दस्य निरुक्ति ही कृतः मरुतो मितराविणो वा मितरोचिनो वा महद्रवन्ति इति वा प्रथम पूज्यम प्रसिद्धाग्निम अनादितः सर्वप्राणिनाम अनुकूलम जातवेद वचनम यज्ञानाम ज्योतिष्टोमादिना कर्तृतया ऋत्विक नामकेषु अध्वर्युहोत्रि उद्गात्र प्रभृतिषु नियामकतया स्थितया तदधीनत्वात् तदर्थवत् इत्युक्तं न्यायेन ऋत्विक नामकं होतारं होत्रनियामकतया विशिष्य सान्निध्यात् तदधीनतं न्यायेन होत्रनामकं ऋत्विजं होतारं इन्द्रियाख्याग्निषु विषय लक्षण हविषाम दातारम विषय भोगप्रदम अग्निम अंगम शरीरम नयति प्रेरयति अग्निदेवः अस्माकं शत्रुभ्यः रक्षति अग्रम यज्ञेषु प्रणीयतो स एव यज्ञस्य प्रमुख देवता देवानां ऋत्विक घृतेनाहूयमानो देदीप्यमान भवति शत्रून् प्रति हिंसकान् प्रति च न स्निह्यति यथा घृता हवन दीदिव प्रतिखमारिखतोद अग्ने त्वं रक्षाश्विनः अग्नये शोभनतया ज्वलिताय पावकाय तीव्र घृतधारया जुहुयात् यया अग्निः सम्यक्तया दीपितं स्यात् सुसमिद्धाय शोचिखे घृतं तीव्रं जुहोतनाम् अग्नये जातवेदसे देवानां दूतं अग्निम् अग्रतः स्थापयति तथा अग्नेः प्रार्थयति हे अग्ने इह अध्वरे त्वं मरुद्देवान् आसादय भो अग्ने त्वं देवानां दूतोऽसि हे अग्ने ऋत्विक यजमाना यज्ञैः कृत्वा त्वं पुनः पुनः समिन्धतां त्वं च स्वशरीरं घृतेनास्मद्दत्तेन वर्धयस्व त्वयि वृद्धे सति यजमानस्य कामाः सत्याः सन्तु ऋग्वेदे अयम् अग्निदेवः प्रायः शतद्वयेन सूक्तेन क्रियमाण मत्स्यार्षं समार्चनं तदीयस्यैश्वर्यस्यैव प्रकाशनं तनुते अग्निदेवस्य माहात्म्यम् आकाशादपि विशालतरं प्रतिपादितं यथा सूक्ते ऋषिः कथयति हे ऋतजात सत्यभूतयज्ञजन्मन् अग्ने तव माहात्म्यं महतो द्विलोकादपि बृहत्तरं हे अग्निदेव त्वं मानुषीणां प्रजानां राजा असुरैरपहृतं धनं त्वं युद्धेन देवाधीनं कृतवानसि अतः तव महिमानं कथयितुम् अनर्हमस्मि अग्निदेवः स्वपूजा परायणान् रक्षति पृथ्वी स्थानेषु सर्वेषु देवेषु अग्निदेवः श्रेष्ठः वर्तते अग्निमरुत्सूक्तोक्तमन्त्राणां प्रतिपाद्य विषयाः प्रतित्यं चारुमध्वरम् इति प्रथम मन्त्रस्य पाठः ॐ प्रतित्यं चारुमध्वरं गोपीथाय प्रहूयसे मरुद्भिरग्न आगहि हे अग्ने त्यं सर्वविध प्रशंसनीयं चारुं आकर्षकं आदरणीयं अध्वरं हिंसारहितं यज्ञं गोपीथाय सोमपानाय प्रकर्षेण आदरेण वा हूयसे आहूयसे यजमानः त्वाम् आदरेण त्वाम् आह्वयन्ति सयुष्माकं अग्रे अग्रे मरुद्भिः मरुत्संज्ञकैः देवैः सह आगहि आगच्छ यजमानाः तां प्रतीच्छन्ति अतः शीघ्रम् आगच्छ नहि देवो नमर्त्यो इति द्वितीयमन्त्रस्य पाठः ॐ नहि देवो नमर्त्यो महस्तवक्रतुं परः मरुद्भिरग्न आगहि हे अग्ने नहि देवः देदीप्यमानः इन्द्रादिदेवः
नहि मर्त्यः मरणधर्मा मनुष्यः महः उत्कृष्टः श्रेष्ठः महान् वा तव भवतः क्रतुं यज्ञं परः उत्कृष्टः अतः अग्ने मरुद्भिः वायुसंज्ञक देवैः सह आगहि आदरेण आगच्छ। जे महो रजसो इति तृतीय मंत्रस्य पाठः। अरियोम्बा जे महो रजसो विदुर्विश्वे देवासो अद्रुहः मरुद्भिरग्न आगहि। हे अग्ने, ये मरुत्संज्ञकाः देवाः रजसः सर्वाणि लोकानि रजसः जलानि वा वर्षणप्रकारः विश्वे सर्वे देवासः देवगणाः अद्रुहः द्रोहरहिताः जलवर्षणेन सर्वेषां प्राणीनामुपकारकाः मरुतः सन्ति। अतः हे अग्ने, मरुद्भिः वायुसंज्ञकदेवैः सह अग्रे अग्रे आगहि आगच्छ। यौग्रा अकर्मान् ऋचुः इति चतुर्थमन्त्रस्य पाठः। ॐ य उग्रा अकर्मान् ऋचुरनाधृष्टा स ओजसाम् मरुद्भिरग्न आगहि। ये मरुतः उग्राः उग्रकर्मकर्तारः तीव्राः अर्कं जलम् आनृचुः उत्पाद्यन्ते वर्षेण जलमुपादितवन्तः ओजसा बलेन अनाधृष्टाः अतिरस्कृताः सर्वेभ्योऽपि प्रबलाः। हे अग्ने, अग्निदेव मरुद्भिः मरुत्संज्ञकदेवैः सह आगहि सुखेन आगच्छ। ये शुभ्राः घोरवर्पसः इति पञ्चममन्त्रस्य पाठः। ॐ ये शुभ्राः घोरवर्पसः सुखत्रासोरिषादसः मरुद्भिरग्न आगहि। हे अग्ने, अग्निसंज्ञक देव ये मरुतः शुभ्राः शुभ्रेत्यादिगुणोपेताः घोरवर्पसः उग्ररूपधारिणः सुक्षत्रासः शोभनधनोपेताः रिषादसः हिंसकानां भक्षकाः सन्ति। हे अग्ने, एतादृशैः मरुद्भिः सह आगहि आगम्यताम्। येनाकस्याधिरोचने इति षष्ठमन्त्रस्य पाठः। ॐ येनाकस्याधिरोचने दिवि देवास आसते मरुद्भिरग्न आगहि। हे अग्ने, अग्निदेव ये मरुत्संज्ञकाः देवाः नाकस्य दुःखरहितस्य सूर्यस्य अधि उपरि दिवि द्युलोके रोचने देदीप्यमानैः देवासः देदीप्यमानाः देवगणाः आसते निवसन्ति त्वं तैः मरुद्भिः देवविशेषैः सह आगहि आगच्छ। जयिङ्खयन्ति पर्वतान् इति सप्तममन्त्रस्य पाठः। ॐ य इङ्खयन्ति पर्वतान्तिरः समुद्रवर्णवम् मा मरुद्भिरग्न आगहि। हे अग्ने, अग्निसंज्ञक देव विशेष ये मरुत्संज्ञकाः देवाः इङ्खयन्ति पर्वतान् मेघान् इङ्खयन्ति चालयन्ति तथा अर्णवम् उदकपूर्णं समुद्रं सागरं तिरः तिरस्करं कुर्वन्ति तैः मरुद्भिः देवविशेषैः आगहि। आ ये तन्वन्ति रश्मिभिः इति अष्टममन्त्रस्य पाठः। ॐ आ ये तन्वन्ति रश्मिभिस्तिरः समुद्रमोजसा मरुद्भिरग्न आगहि। हे अग्ने, अग्निसंज्ञक देवविशेष ये मरुतः मरुद्गणाः देवविशेषाः रश्मिभिः सूर्यकिरणैः सह आतन्वन्ति आप्नुवन्ति ये ओजसा बलेन समुद्रं सागरं तिरः तिरस्कुर्वन्ति। हे अग्ने, एतादृशैः प्रशस्तबलैर्युक्तैः मरुद्गणैः देवैः सह आगहि आगच्छताम्। अवित्वा पूर्वपीतये इति नवममन्त्रस्य पाठः।
ॐ अवित्वा पूर्वपीतये सृजाविसोम्यं मधो मरुद्भिरग्न आगही। हे अग्ने देव विशेष पूर्वपीतये पूर्वकाल एव पान आये त्वाम भवन्तं प्रति सोम्यं सोम संबंधिनं मधु मधुर रसम अभिपूर्णतः सृजामि सर्वतः संपादयामि। अतः हे अग्ने त्वं मरुद्भिः मरुत् संज्ञक देव विशेषैः सह सार्धं आगहि आगच्छ। ऋग्वेदस्य साकल शाखायाः प्रथम मंडलस्य एकोनविंशे सूक्ते अग्नि मरुत् सूक्तं पठितं वर्तते। अस्य सूक्तस्य ऋषिः मेधातिथिः अग्नि मरुतौ देवते गायत्री छंदः अस्याम ऋचि मेधा तिथि ऋषि विशेषेण अग्निम मरुताम च यज्ञ सोमपानाय आह्वानम करोति। अग्निः मरुद्भिः देवैः सह अध्वरे सोमं पिबति इत्यस्मिन् सूक्ते दृश्यते। मरुतः शुभ्राः शत्रु संहारणे कुशलाः स्वकीय परिभ्रमणेन झंझावातेन वृक्षान् कंपयन्ति। सर्वत्र जनाः प्रलयमवलोक्यन्ते लोकाः समस्ताः सुखिनः पृथ्वी सस्यशालिनी भवति। द्रोहरहिताः मरुतः नानाविधैः क्रियाभिः पृथ्वीं तर्पयन्ति। अस्मिन् पाठे ऋग्वेदस्य अग्नि मारुत सूक्तस्याध्यात्मिकं सामाजिकं चाध्ययनं तथा तत्रोपवर्णितानां ऐहिक आमुष्मिक लौकिक पारलौकिक फलप्रदात्रीणां विषयाणां चाध्ययनं भवता कृतम्। अग्रिमे पाठे भवान् ऋग्वेदस्य सूर्यसूक्तस्याध्ययनं करिष्यति। धन्यवादः।